क्षीरेण स्त्रपयामि दधिक्रावणोकारसं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयोगं सुदारसदो दधनास्त्रपयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्परात् स्वच्छिद्रेम पवित्रेम सूर्यस्य रश्मिभिः आज्येन स्त्रपयामि मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्तोषधीः मधुनकं रुद्रा अभिदो दिक्षु सिदासहस्रशो वैशाखं एडयीमहे असव्यो वसर्पतनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्वायुधाय अनादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यविशुदिस्तवारे अस्मन्निदेहितं श्रीजम्भवे नमः। जाताञ्च विश्यमानाञ्च अमृते सत्ये प्रतिष्ठिता अथर्वमिदं मे गोपाय लहमन्नमिहायुषे अगद्दायोषीदतनो शङ्कुस्य पशुर्मे गोपाय त्रिपादो ये चतुष्पदा अष्टाशपाशहिहाग्ने एकेशे भाशुखाः सम्प्रदभा मे गोपाय ते सभ्या सभासदः कानन्द्रयावदः कुरु सर्वमायुरुपासदा नमो प्रातपतये नमो गणपतिधपतये नमस्ते यत्र लम्बो